अथ सप्तदशोऽध्यायः। श्रीशुक उवाच यतश्चान्तर्हितोऽनन्तस्तस्यै कृत्वा दिशे नमः। विद्याधरश्चित्रकेतुश्चचार गगने चरः। सलक्षं वर्षलक्षाणामव्याहतबलेन्द्रियः। स्तूयमानो महायोगी मुनिभिः सिद्धचारणैः। कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रीभिर्गापयन् हरिमीश्वरम्। एकदा स विमानेन विष्णुदत्तेन भास्वता गिरिशं ददृशे गच्छन् परीतं सिद्धचारणैः। आलिङ्ग्याङ्कीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्याः शृण्वत्या जहासोच्चैस्तदन्तिके। चित्रकेतुरुवाच एष लोकगुरुः साक्षात् धर्मं वक्ता शरीरिणाम्। आस्ते मुख्यः सभायां वै मिथुनीभूय भार्यया। जटाधरस्तीव्रतपा ब्रह्मवादी सभापतिः। अङ्कीकृत्य स्त्रियं चास्ते गतहरिः प्राकृतो यथा। प्रायशः प्राकृताश्चापि स्त्रियं रहसि बिभ्रति। अयं महाव्रतधरो बिभर्ति सदसि स्त्रियम्। श्रीशुक उवाच भगवानपि तच्छ्रुत्वा प्रहस्यागाधधीर्नृप। तूष्णीं बभूव सदसि सभ्याश्च तदनुव्रताः। इत्यतद्वीर्यविदुषी ब्रुवाणे बह्वशोभनं। रुषाः देवी धृष्टाय निर्जितात्माभिमानिने। पार्वत्युवाच अयं किमधुना लोके शास्ता दण्डधरः प्रभुः। अस्मद्विधानां दुष्टानां निर्लज्जानां च विप्रकृत। न वेदधर्मं किल पद्मयो निर्न ब्रह्मपुत्रा भृगुनारदाद्याः। न वै कुमारः कपिलो मनुश्च येनो निषेधन्त्यतिवर्तिनं हरम्। येषाम् अनुध्येयपदाब्जयुग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयं। यः क्षत्रबन्धुः परिभूय सूरीन् प्रशास्ति धृष्टस्तदयं हि दण्ड्यः। नायमर्हति वैकुण्ठपादमूलोपसर्पणं। सम्भावितमतिस्तब्धः साधुभिः पर्युपासितम्। अतः पापीयसीं योनिमासुरीं याहि दुर्मते। यथेह भूयो महतां न कर्ता पुत्रकिल्बिषम्। श्रीशुक उवाच एवं शप्तश्चित्रकेतुर्विमानादवरुह्य सः। प्रसादयामास सतीं मूर्ध्ना नम्रेण भारत। चित्रकेतुरुवाच प्रतिगृह्णामि ते शापम् आत्मनोऽञ्जलिनाम्बिके। देवैर्मर्त्याय यत्प्रोक्तं पूर्वदिष्टं हि तस्य तत्। संसारचक्र एतस्मिन् जन्तुरज्ञानमोहितः। भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा। नैवात्मानपरश्चापि कर्ता स्यात् सुखदुःखयोः। कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च। गुणप्रवाह एतस्मिन् कः शापः कोऽन्वनुग्रहः। कः स्वर्गो नरकः को वा किं सुखं दुःखमेव वा। एकसृजति भूतानि भगवानात्ममायया। येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कलः। न तस्य कश्चिद्दयितः प्रतीपो न ज्ञाति बन्धुर्न परो न च स्वः। समस्य सर्वत्र निरञ्जनस्य सुखेन रागः कुत एव रोषः। तथापि तच्छक्तिविसर्ग येषां सुखाय दुःखाय हिताहिताय। बन्धाय मोक्षाय च मृत्युजन्मनोः शरीरिणां संसृत एव कल्पते। अथ प्रसादयेन त्वां शापमोक्षाय भामिनी। यन्मन्यसे असाधूक्तं मम तत्क्षम्यतां सति। श्रीशुक उवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्दम। जगामस्वविमानेन पश्यतो स्मयतोस्तयोः। ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीत्। देवर्षिदैत्यसिद्धानां पार्षदानां च शृण्वताम्। श्रीरुद्र उवाच दृष्टवत्यसि शुश्रोणि हरेरद्भुतकर्मणः। माहात्म्यं भृत्यभृत्यानां निःस्पृहाणां महात्मनां। नारायणपराः सर्वे न कुतश्चन बिभ्यति। स्वर्गापवर्गनरकेष्वपि तुल्यार्थदर्शिनः। देहिनां देहसंयोगाद्द्वन्द्वानीश्वरलीलया। सुखं दुःखं मृतिर्जन्म शापोऽनुग्रह एव च। अविवेककृतः पुंसो ह्यर्थभेद इवात्मनि। गुणदोषविकल्पश्च भिदेव स्रजिवत्कृतः। वासुदेवे भगवति भक्तिमुद्वहतां नृणां। ज्ञानवैराग्यवीर्याणां नेह कश्चिद्व्यपाश्रयः। नाहं विरिञ्चो न कुमार नारदौ न ब्रह्मपुत्रा मुनयः सुरेशाः। विदामयस्य हितमंशकांशका न तत्स्वरूपं पृथगीशमानिनः। न ह्यस्यास्ति प्रियः कश्चिन्नाप्रियः स्वः परोऽपि वा। आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः। तस्य चायं महाभागश्चित्रकेतुः प्रियोऽनुगः।
सर्वत्र समदृक्शान्तो ह्यहं चैवाच्युतप्रियः तस्मान्न विस्मयः कार्यः पुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु समदर्शिषु। श्रीशुक उवाच इति श्रुत्वा भगवतः शिवस्योमाभिभाषितं बभूव शान्तधीराजन् देवी विगतविस्मया। इति भागवतो देव्याः प्रतिशप्तुमलन्तमः मूर्ध्ना सञ्जगृहे शापमेतावत्साधुलक्षणं जग्ने त्वष्टुर्दक्षिणाग्नौ दानवीं योनिमाश्रितः वृत्र इत्यभिविख्यातो ज्ञानविज्ञानसंयुतः। एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि वृत्रस्यासुरजातेश्च कारणं भगवन्मतेः। इतिहासमिमं पुण्यं चित्रकेतोर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धाद्विमुच्यते। य एतत् प्रातरुत्थाय श्रद्धया वाग्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमां गतिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुशापो नाम 17 अध्यायः।